আধা सामवेदीयकेनोपनिषत् प्रथमखण्डः ॐ माप्यायन्दु ममाङ्कानि वाक्प्राणचक्षुश्रोत्रमदोबलमिन्द्रियाणि च सर्वाणि सर्वं उपनिषदम् माहं ब्रह्म मा ब्रह्म निराकरोत् अनिराकरणमस्तु अनिराकरणं मे अस्तु तथा निरदेय उपनिषत्सु धर्माः ते मयि सन्धु ते मयि सन्धु ॐ शान्ति शान्ति शान्तिः ेशिदं पदधिप्रेक्षितं मनः केन प्राणप्रथमप्रैधियुक्तः केनेशिदां वाजमिमां वदन्ति चक्षुः श्रोत्रं कौ देवो युनक्ति श्रोत्रस्य श्रोत्रं मनसो मनोयह, वाजोह वाजम् सौप्राणस्य प्राणः चक्षुषच्चक्षुरधिमुच्य धीराः प्रेत्यास्माल्लोकात् अमृता भवन्ति न तत्र चक्षुर्गच्छति न वा नो मनः न विक्मः न विजानीमः यदेतदनुशिष्याद् अन्यदेव तद्विदिताद् अधो अविदिदादधि इति शुश्रुमपूर्वेषां येनस्तद्विचक्षिरे यद्वाचानभ्युद्धितं येन वागभ्युद्ध तथेव ब्रह्मत्वं विद्धि नेदं यदिदमुपासदे यन्मनसा न मनुदे एनाहुर्मनो मथम् तथेव ब्रह्मत्वं विद्धि नेधं यदिदमुपासदे यच्चक्षुषा न पश्यति येन चक्षुंषि पश्यति तथेव ब्रह्मत्वं विद्धि नेधं यदिदमुपासदे यत् श्रोत्रेण न शृणोति येन श्रोत्रमिदं श्रुतं तथेव ब्रह्मत्वं विद्धि नेदं यदिदमुपासदे यत्प्राणेन न प्राणिति येन प्राणप्रणीयते तथैव ब्रह्मत्वं विद्धि नेदं यदिदमुपासते इति प्रथमखण्डः समाप्तः अध द्वितीयखण्डः यदि मन्यसे सुवेदे दभ्रमे पापि त्वं वेत्तब्रह्मणो रूपं यदस्य त्वं यदस्य देवेषु अधनुमीमांस्यमेव ते मन्ये विधितं नाहं मन्ये सुवेदेधि नो न वेदे वेद च यो नस्तद्वेद तद्वेद नो न वेद च यस्यामदं तस्य मदं मतं यस्य न अविज्ञानं विजानदां विज्ञानमविजानदां प्रतिबोधविधितं मदम् अमृतत्वं हि विन्ददे आत्मना विन्ददे वीर्यं विद्यया विन्द्यते अतम् इह चेदवेदि अदसत्यमस्ति न चेदिहा वेदि महदे विनष्टिः भूतेषु भूदेषु रिजित्यधीराः प्रीत्यास्मान् लोकादमृता भवन्ती इति द्वितीयखण्डः समाप्तः ॐ शान्ति शान्ति शान्तिः हरिः ओं श्रीगुरुभ्यो नमः हरिः ॐ तत्सद्